जाताः एषा लोक इमाः प्रजाः एताव विभूतियोगञ्च मम यो वेति तत्त्वतः सोऽविकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मत्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं दुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विपुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रविशिमे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव न हि ते बहवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावन भूदेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वौ व्याप्य तिष्ठसि कतौ विद्यामहय्योहिन् त्वां सता परिचिन्तयन् केषु च भावेषु सिन्त्योऽसि बहवन्मया विस्तरेणात्मनो योगं विभूतिञ्च जनार्दन भूयः कथय तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्रातान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतानामन्त एव च आदित्यानामहौ विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि विद्येशो यक्षरक्षसां वसूनां भावगश्चास्मि मेरुशिखरिणामहं पुरोदशाञ्च मुख्यं मां विद्धि पार्थ बृहस्पतिम् सेनानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामः संयेगमक्षरं यज्ञानाञ्जभयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवशमस्वानां विद्धि माममृतोद्भवम् ऐरावतं नराणां च नरातिपम् आयुतानामहौ वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि गन्धर्वः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं जषाणां महरश्चास्मि स्रोदसामस्मि जाह्नवी सर्काणामातिरन्तश्च मद्यं चैवाहमर्जुन अध्यात्मविद्यानां
वातः प्रवततामहम् अक्षराणामकारोऽस्मि त्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः ताताहौ विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिः श्रीर्वाक् च नारीणां स्मृतिर्मेधा धृतिः क्षमा बृहत्सामा तथा साम्नां गायत्री छन्दसा सामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः द्योतञ्चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहं वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनीनामव्यहौ व्यासः कवीनामुषणा कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्छापि सर्वभूतानां बीजं ततहमर्जुन न ततस्ति विना यत् स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एष दूते शतः प्रोक्तः विभूतेर्विस्तरो मया यत् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशशम्भवम् अथवा बहुनैतेन किञ्ज्ञातेन तवार्जुन विष्टप्याहमिदं कृत्स्नम् एकांशेन स्थितो जहत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहायं विगतो मम भवाप्यौ हि भूतानां श्रुतौ विस्तरशो मया त्वत्तः कमलभक्त्राक्ष माहात्म्यमभिचाव्ययम् एवमेतत् यदा तत्त्वम् आत्मानं परमेश्वर दृष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि सच्चक्यं मया दृष्टुमदिप्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। पश्य भगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुदस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत एकैकस्थं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यच्चान्यत् द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अन्येनैव चक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वर हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्र नयनम् अनेकाद्भुतदर्शनम् दिव्याभरणं दिव्यानेकाद्ययाहितं दिव्यमालामरन्दरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखं दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि पाश्चदृशी सा स्यात् वासस्तस्य महात्मनः तत्रैहस्तं जगत्कृष्णं प्रविविक्तमनेकता अपश्यत् देवदेवस्य शरीरे पाण्डवस्तथा ततः स विस्मयाविष्टः
इष्टो रामा धनञ्जयः प्रणम्य शिरसा देवं युधाञ्जलिरभाषत। अर्जुनोवाच पश्यामि देवांस्ततदेव देहे सर्वां सदा भूतविशेषसङ्गान् प्रह्वणामीशं कमलासनस्थं ऋषिं स सर्वान् रहांसि दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्नमद्य न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप गिरीडिनं गदिनं चक्रिणं च तेजो राशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् तीर्थानलार्कात् गुणप्रमेयं तमक्षरं परमो वेदितव्यं तमस्य विश्वस्य परन्निधानं त्वमव्ययशाश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिशेखनेत्रं पश्यामि त्वां सुदाशवक्त्रं स्वतेजसा विश्वमिदं तपन्तं विपृथिवयोरिदमन्तरं हि व्याप्तं त्वैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमत्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सूरसङ्घविशन्ति केचित् पीता प्राञ्जलयो गणन्ति स्वतीत्युक्त्वा महर्षिसिद्धसङ्गाः स्वन्ति त्वां सिद्धिः पुष्कलाभिः रुद्रादित्यवसवो यशसः रुद्रादित्यो वसवो ये स सात्याः विश्वेश्विनौ मरुदश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गाः वीशन्ते त्वां विश्वमिदाश्चैव सर्वे रूपं महत्ते बहुवक्त्र नेत्रं महाबाहुरुपादं बहूदरं बहुदंष्टकालं दृष्ट्वा लोका प्रव्यथि तास्तदाहं नभस्पृशं दीप्तमनेकवर्णं यात्ताननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा हृदिं न विन्दामि शमं च विष्णु तं शाखरालानि च ते मुखानि दृष्ट्वैव कालानलसन्निवानि दिशो न जाने न लभे शर्म विसीद देवेश जगन्निवास अमीच त्वां धृतराष्ट्रस्य धृतराष्ट्रस्य पुत्राः सर्वे सहैवावनिबालसङ्गैः भीष्मद्रोणः सूतपुत्रस्तथासौ सहास्मदीयैरपि योगयुक्तैः पत्राणि ते त्वरमाणा उशन्ति तं शाकरालानि भयानकानि केचित् विलग्ना दशनान्तरेषु सन्दृश्यन्ते शूर्मिदैरुत्तमाङ्गैः यथा नदीनां बहवोऽम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि परलोकवीराः विशन्ति वक्त्राणि विज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्गाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि समृद्धवेगाः लेलिह्यसे प्रसमानः समन्दात् लोकान् समक्रान् पदनैर्फलद्भिः तेजोभिरापूर्य जगत्समक्रं पासस्तदोक्ता प्रदभन्ति विष्णु आत्यात्मिको भवानुग्ररूपः नमोऽस्तु देववरप्रसीद विज्ञादिभिच्छामि भवन्नमात्यन् न हि प्रजानामि तव प्रवृत्तिं श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृत्तः लोकान् समाहर्तुमिह प्रवृत्तः इतेऽपि त्वां न भविष्यन्ति सर्वे एव स्थिता प्रत्यनीकेषु योताः तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् पुंस्व राज्यं समृद्धं मयैवेते निहता पूर्वमेव निमित्तमात्रं भव सद्यसास्मिन्
द्रोणं च भीष्मं च जयद्रथं च कर्णं तदान्यनपि योधवीरान् मया कदांस्त्वं च हिमा विदिष्टाः यद्यस्व चेदासि रणे सवन्तान् सञ्जय उवाच एतदित्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः नमस्कृत्वा भूय एवाह कृष्णं सकद्गतं वीतभीतप्रणम्य अर्जुनोवाच स्थाने ऋषिकेश तव प्रतीत्या जगत्प्रविश्यत् अनुरुध्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्मात् च तेने नमरेन्महात्मन् गरीयसे ब्राह्मणोऽप्याधिपत्वे अनन्तदेवेश जगन्निवास तमक्षरं सदसत् तत्परं यत् तमादिके देव पुरुषः पुराणः तमस्य विश्वस्य परं परं निधानं वेत्तासि वेद्यं च परं च ताम त्वया ततं विश्वमनन्तरूप वायुर्यमो निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादपृष्ठदस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामिरविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रसवै यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानं तवेदं मया प्रणयेन वापि यच्चावः सात्तमसत्कृतोऽसि विहारशय्यासनभोजनेषु एकोदवाप्यच्युत तत्समक्षं तच्छामया त्वामहमप्रमेयं पितासि लोकस्य सरासरस्य रामस्य पूज्यस्य गुरुर्भरीयान् नत्मत् समोऽस्त्यप्यधिकः कुतोऽन्यः लोकत्रयेत्यप्रतिमप्रभाव तस्मात् प्रणम्य प्रणिताय कायं प्रसादये त्वा महमीशमीड्यं विदेव पुत्रस्य सखेत सख्युः प्रियप्रियार्हसि तव देव सोढुम् अदृष्टपूर्वं विषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तथैव मे दर्शयतेव रूपं प्रसीद देवेश जगन्निवास दिनं तदिनं चक्रगस्तं इच्छामि त्वां दृष्टुमहं तथैव तेनैव रूपेण सदृजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमात्मयम् यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञात् गयनैर्नतानैः न च क्रियाभिर्न तपोभिरुग्रहैः एवं रूपः शक्य अहं नृलोके दृष्टुं तदन्येन गुरुप्रवीर माते व्यतामास विमूढभावः दृष्ट्वा रूपं घोरमित्रुं ममेदं यभेदप्रीतमाना पुनस्त्वं तदेव मे रूपमिदं प्रपश्ये सञ्जय उवाच नित्यर्जुनो वासुदेवस्तदोत्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च पीतमेनं भूत्वा पुनः सौम्य महात्मा अर्जुनोवाच निष्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्यु संवृत्तः सते चाप्रकृतिशतः सुदुर्दर्शमिदं भगवानुवाच सुदुर्दर्शमिदं रूपं दृष्टवानसि जन्मन देव अब्जस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहौ वेदैर्न तपसा न दानेन न स्वेच्छया शक्य एवं विदो दृष्टुं दृष्टवानसि मायता भक्त्या गणन्यः शक्यः अहमेव विदोऽर्जुन ज्ञातुं दृष्टिं प्रवेष्टुं च परन्तप मत्कर्म
मत्परः परमः मद्भक्तः सङ्गवर्जितः निर्वैरः सर्वभूतेषु यः समे मामेति पाण्डव। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपाप्यभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्ता स्वां पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयो भेदाः तेने युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमसञ्चयम् च गूढस्थमचलम् ध्रुवम् असंनियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेक सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवन्तिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यानन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यस्य मय्येव अथ ऊर्ध्वं च संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अभ्यासभ्यसमर्थोऽसि मत्कर्म परमो भव मत्कर्तमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथ तप्यशक्तोऽसि कर्तुं मद्योगमश्रितः सर्वकर्मान् फलत्यागन् ततः कुर्व यथात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मानोद्विजते लोकः लोकानोद्विजते च यः हर्षमष्टभयोद्वेगैः मुक्तो यः स च मे प्रियः अनभेशश्चिचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भां परित्यागी समप्रियः यो हे हृष्यति न द्वेष्टि
न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यस मे प्रियः शत्रौ च मित्रे च तथा मानापमानयोः शीतोषणसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दासुधीर्मौनी सन्तुष्टो येन केनचित् अनीत्येतः सुधीर्मतिः भक्तिमान् मे प्रियो नरः ये तु मृतमिदं यातो यथोक्तं पर्युपासते शतथाथान् मत्परमः भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञ विभागयोगः। श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतज्ज्ञो वेति तं प्राहुः क्षेत्रज्ञ इति तत्विदः क्षेत्रज्ञं चापि मा विद्धि सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तत्क्षेत्रयच्च यादृच्च यद्विकारी यदश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपथैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं सङ्काधश्चेतनाधृतिः एतच्क्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमधम्बित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्राधारगृहानितिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तचेत देशसेवित्वम् अरधिर्जनसंसदि अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानै यथोऽन्यथा ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्थन्नासतुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृक्षैव निर्गुणं गुणभोक्तृ बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मत्वात् तद्विज्ञेयम् दूरस्थं शान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् ग्रसिष्णुप्रभविष्णु च ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं श्रुति सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः
मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषं चैव विध्यनाति उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुः प्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिज्ञान गुणान् कारणं गुणसङ्गोऽस्य सदसत्योनिजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एव वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वमजानन्तः श्रुत्वान् एभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति पराङ्गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यथा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तथा अनाद्यत्वान् निर्गुणत्वान् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्याद् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यदा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूयः प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गताः इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि नोपजायन्ते प्रलये न व्यतन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययं तत्र सत्त्वं निर्मलत्वात् प्रकाशगमनामयं सुखसङ्केन बध्नाति ज्ञानसङ्गेन चानक रजोराहात्महौ वित्ति दृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं
तमस्त्वज्ञानजौ वित्ति मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्चयति रजः कर्मणि भारत ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यथा तथा विद्यात् विवृत्तं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृत्ते भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृत्ते कुरु नन्दन यदा सत्त्वे प्रवृत्तेदु प्रलयै याति देहभृत् तदोत्तमविताल्लोकान् अमलान् प्रतिपद्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुकृतस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्ताः अतो गच्छन्ति तामसाः नान्यन् गुणेभ्यः कर्तारं यथा द्रष्टानुपश्यति गुणेभ्यश्च परौ वेति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देहसमुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणान् नेतान् अधीतो भवति प्रभो किमाचारः कथञ्चैतां स्त्रीन् गुणान्नतिवर्तते श्रीभगवानुवाच प्रकाशञ्च प्रवृत्तिञ्च मोहमेव च पाण्डव न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनः गुणैर्यो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्कते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिभक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माञ्च योऽव्यभिचारेण भक्तियोगेन सेवते सकुणान् समधीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमघः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्चोर्ध्वं प्रसुतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चातिर्न सम्प्रतिष्ठा अश्वत्थमेनं तु विरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्
परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत्तः प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषाः अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छा पदमव्ययं तत् न तद्भासयते सूर्यः न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रमान्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्ति चेतसः यदादित्यगतं तेजः जगद्भासयत्यखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकं गामाविश्य च भूतानि धारायं यः मोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टः मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वारहमेव वेद्यः वेदान्तकृद्वेदविदेव चाहं द्वविमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य निवर्तव्यय ईश्वरः यस्माक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अथोऽस्मि लोके वेदे च प्रतितः पुरुषोत्तमः यो मामेव सम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पदविभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः तानन्तमश्च यज्ञस्य स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरभैषुनम् दया भूतेष्वलोलुप्त्वं माध्वं क्षीरचापलं देजगक्षमा धृति शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदन् दैवीम् अभिजातस्य भारत तम्बो धर्मोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीम् दैवी सम्पत्तिमोक्षाय निबन्धाय सुरीमता मासु च सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरश्च प्रोक्तः आशूरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः नौषञ्चन्नाभिचाचारः न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम्
अप्रसस्परसम्भूतं किमज्ञात् कामहैतुकम् हेदान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्प बुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगदोहिताः काममाश्रित्य दुष्पूरं दम्भमानमधान्विताः मोगात् गृहीत्वा सद्ग्रहान् पर्वर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च यांच प्रलयान्तामुपाश्रिताः कामोपभोगं परमाः एतावदिति निश्चिताः आशाभाषशतैर्भक्ताः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयात् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीतमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोहि सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि गोन्योऽस्ति सदृशो मया यक्ष्ये तास्यामि मोदिष्ये हृदयज्ञानविमोहिताः अनेकचित्तविभ्रान्तः मोहजालसमावृताः प्रसक्तः कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविताः सप्तः सदप्ताः सन धनमान मदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं तर्पं कामं क्रोधं च संश्रिताः ममात्मपरदेहेषु व्रद्विषयन्तोऽप्य सूयगाः दानहन् विषक्रूरान् संसारेषु नराधमान् क्षिपां यजस्मरमशुम्बान् आशूरीष्वेव योनिषु आसूरीयोनिमापन्नाः मूढा जन्मनि जन्मनि माम प्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येतं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मादेतत्रयन्तयेष एतैर्विमुक्तः कौन्तेय धमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न शुकन्न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविता नोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रियविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा कृष्ण सत्तमोह रजस्तमः। श्रीभगवानुवाच विविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यच्चत्र स एव सः यजन्ते सात्विका देवान् यक्षांसि राजसाः प्रेतान् भूतगणां शान्त्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्तः कामराः बलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं
सात्विक्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तव तथा दानं येषां वेदमिदं शृणु आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्तनाः तस्यास्मिता स्थिरविद्याः आकारः सात्विकप्रियाः खड्गं ललवणात्मिक्ष्ण तीक्ष्णारुक्ष इताकिन आहारराजसश्रेष्ठाः दुःखशोकामयप्रदाः यातयामङ्कदरसं भूतिपर्षितं च यत् उच्छिष्टममिषामेत्यं भोजनं तामसप्रियम् अपलाकाङ्क्षिभिर्यज्ञः विदुष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु बलं दम्भार्थमपि चैव यत् उच्यते वरदश्रेष्ठ नैयज्ञं विद्धि राजसं विधिः नमस्विष्टान्तं मन्त्रहीनमदक्षिणं श्रद्धा विरहितैर्यज्ञं तामसं परिसक्षते देवद्विजगुरुव्याज्ञ भोजनं शौचमाचरं ब्रह्मचर्य अहिंसा च शारीरं तव उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियकिदं च यत् स्वाध्यायायाभ्यसनं चैव वाङ्मयं तव उच्यते मनःप्रसाद सौम्यत्वं मौनमात्मविनिग्रहः पावसंशुद्धिर्वेद तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिसक्षते सत्कारमानभूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढग्रहाणात्मनो यत् पीडया क्रियते तपः परस्योत्साधनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतोऽनुपकारिणे देशे कालसपात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्कृतम् अदेशकाले युक्तानाम् अपग्रभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिवृत ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विविधा पुरा तस्मादो विद्युता कृत्य यज्ञतान तपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय मलयज्ञतपक्रियाः दानक्रियासहिताः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चत्तत् पार्थ उच्यते यज्ञे तपसि दाने च सिद्धिस्थिति सोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया कृतं तत्त्वं तपस्तप्तं कृतं च यत् असदि युज्यते पार्थ न च तत्प्रेत्य नोहित ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। ॐ श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं याहस्य च ऋषिकेश पृथक्केसि निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं
सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागौ विचक्षणाः त्याजन् दोषपदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपकर्म न त्याज्यमिति चापरे निश्चयं शृणु मे यतत्र त्यागे भरतसत्तम त्यागो हि पुरुषौ व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपकर्म न त्याजं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहातस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभयात् त्यजेत् सत्कृत्वा राजसन्त्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न द्वेष्ट्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनां प्रेप्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधं विविधा च पृथक् चेष्टाः दैवं चैवात्र पञ्चमं शरीरवाङ्मनोभिर्यते कर्म प्रारभते नरः न्यायौ वा विपरीतौ वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु पश्यत्यकृतबुद्धित्वान् न च पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिरस्य न लिप्यते न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना कारणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं ज्ञानाभावान् पृथक्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानौ विद्धि राजसं यत्तु कृत्स्नवदेकेऽस्मिन् कार्ये सक्तमहैतुकम् आदत्वार्थवदल्पञ्च तत्तामसमुदाहृतं नियतं सङ्करहितम् अरागद्वेषतः कृतम् अपलप्रलब्धं
प्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसमुदाहृतम् अनबन्धं क्षयं हिंसान् अनपेक्ष्य च पौरुषम् मोहाधारभ्यते कर्म यत्तत्तामस समुच्यते मुक्तसङ्गो नहौ वादी धृत्युत्साहः समन्वितः सिद्ध्यो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेप्सुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतस्तप्तः षठो नैष्कृतिकोलसः विषादी दीर्घचूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति बुद्धेशा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं च कार्यमेव च अयतावत् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते स तमसावृता सर्वार्थान् विपरीतां च बुद्धि सा पार्थ तामसी धृत्या यया धारयते मनःप्राणेन्द्रियक्रियाः योगेनाव्यभिचारिता धृति सा पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेघमेधाः धृति सा पार्थ तामसी सुखं द्विविधानि त्रिविधं शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्ताञ्च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादचम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंवृतं यदग्रे चानुबन्धे च सुखं मोगनमात्मनः निद्रालस्य प्रमादोतं तत्तामसमुदाहृतं न तदस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिर्जैर्मुक्तं यदेभिर्ष्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रतिभक्तानि स्वभावप्रभवैर्गुणैः शमेदमस्तभश्चौचं शान्तिराजवमेव च ज्ञानौ विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं सौर्यं तेजो धृतिर्दाक्ष्यं युद्धे चाप्यपलायनं दानमीश्वरभावश्च शास्त्रं कर्म स्वभावजं कृषि गौरक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं
परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यत प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मास्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि न त्यजेत् सर्वारम्भा हि दोषेण धूमेनाग्निरिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृगः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषव्युदस्य च विविक्तसेवी लघ्वाशी यत वाक्काय मानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं फलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिर्लभते परा भक्तैः मामभिजानाति यावान् यश्चास्मि यत्तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशध्ये तदनन्तरं सर्वकर्मण्यपि सदा पूर्वाह्नो मध्यपाश्रयः मत्प्रसादात् तव वाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् हरिष्यसि अत चेत्त्वमहङ्कारन् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैषौ व्यवसायस्ते प्रकृतिस्थान् योक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि मोहात् करिष्यस्य वशो विद्यते ईश्वर सर्वभूतानां हृद्देशेषु न तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमौ वचः इष्टोऽसि मे दृढमिति
ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते न तपस्काय न भक्ताय कदाचन न चाशुश्रवे सवाक्यं न च मायोऽभ्यसूयति यैहिमं परमं गुह्यं मद्भक्तेष्वभिदास्यति भक्तिं मयि परां कृत्वा मामे वैश्य यत् संशयः न च तस्मान् मनुष्येषु कच्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यप्रियतरो भुवि अद्येष्यते च य इमं धर्म्यं संवादमावयोगो ज्ञानयज्ञेन तेनागम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो परनरः सोऽभिमुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणां कच्चिदेतत्सुत्रं पार्थ त्वैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणस्तस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतं सन्देहः करिष्ये वचनं तव सञ्जय उवाच इत्यहौ वासुदेवस्य आर्तस्य च महात्मनः संवादमिममश्रौचम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् ये तद्गुह्यतमं परं योगेश्वरात् कृष्णात् साक्षात् कथयत स्वयं राजन् संस्मृत्य संवादमिमम् अद्भुतम् केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य रूपन्मत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोद्भूतिः ध्रुवाणीतिर्मतिर्मम यत्तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवाणीतिर्मतिर्मम तच्च संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः यत्र योगेश्वर कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवाणीतिर्मतिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः
सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेधात्मयुत्सवः मामका पाण्डवाश्चैव किमकुर्वत सञ्जय। ओम श्री परमात्मने नमः। अथ श्रीगीता माहात्म्यम्। तरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणी प्रारब्धं बुध्यमानस्य कथं भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धं बुध्यमानो हि गीताभ्यासरतः सदा समुक्तः सुखी लोके कर्मणा नोपलिप्यते महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शन्न कुर्वन्ति नरनीदलमम्बुवते। गीताया पुस्तकै यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे वेदेवाश्च ऋषयः योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धव पार्श्वदैः सगायो जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारश्च पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वीं निवसामि सदैव हि गीता श्रेयहं तिष्ठामि गीता मे चोत्तमं गृहम् गीता ज्ञानमुपाश्रित्य त्रीन् लोकान् पालयाम्यहम् गीता मे परमा विद्या ब्रह्मरूपाण संशयक अर्धमात्राक्षरा नित्या स्वानिर्वाच्य पदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनं वेदत्रयी परानन्दा तत्त्वार्थज्ञानसंयुता योष्ठादशजपो नित्यम् नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् पाठे समग्रे सम्पूर्णे ततोऽर्थं पाठमाचरेत् तथा गोदानजं पुण्यं लभते नात्र संशयः त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडञ्जपमानस्तु सोमयागफलं लभेत् एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गुणो भूत्वा वशे चिरम् अध्यायं श्लोकपादौ वा नित्यय्य पठते नरः सयाति नरता यावत् मन्वन्तरौ वसुन्धरे गीताया श्लोकदशकं सप्तपञ्चशदुष्टयम् द्वौ त्रीनेकं तदर्थौ वा श्लोकानाय पठे नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम् गीता पाठसमायुक्तः मृद्धो मानुषता व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमा गीतेद्युच्चारसंयुक्तः मित्र म्रियमाणो गतिर्लभेत् गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते गीतार्थान् ध्यायते नित्यं
कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदं गीतामाश्रित्य बहवः बुभुक्षो जनघादयः निर्दूतकल्मषा लोके गीतायाथा परं पदं गीताया पठनं कृत्वा माहात्म्यन्नैव यः पठेत् वृद्धा पाठो भवेत् तस्य श्रम एव हुता कृतः एतन्माहात्म्यसंयुक्तं गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात् सूत उवाच माहात्म्यमेतत् गीतायां मया प्रोक्तं सनातनं गीतान्ते च पठेत् यस्तु यदुक्तं तत्फलं लभेत् इति श्रीवराहपुराणे श्रीगीतामाहात्म्यं सम्पूर्णम्। जय भगवद्गीते जय भगवद्गीते हरिय कमल विदारिणि हरिय कमल विदारिणि सुंदर सुगुणीते जय भगवद्गीते धर्म सुमत्म प्रकाशिनि कामासक्तिकरा तत्त्वज्ञान विकाशिनि विद्या ब्रह्मपरा जय भगवद्गीते निश्चल भक्ति विदायिनि निर्मलमलहारी शरणरहस्य प्रदायिनि सद्विधि सुखहारी जय भगवद्गीते रागद्वेष विधारिणि कारिणि मोद सदा भवभयहारिणि दारिणि परमानन्दप्रदा जय भगवद्गीते आसुरभाव विनाशिनि नासिनि तमरजस्रजनी दैवी सद्गुणप्रदायिनि हरिरसिका रजनी जय भगवद्गीते समता त्याग सिखावणि हरिसुख की वाणी सकल शास्त्र की स्वामिनी श्रुतियों की रानी जय भगवद्गीते दया सुधा वर्षावणि माधु कृपा की जय हरिपद प्रेम दान हर अपनो करली जय भगवद्गीते हरिः कमल विकारिणि सुंदर सुगुणीते जय भगवद्गीते
शान्ति। ॐ पूर्णमद पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शान्ति शान्तिः।